जय श्री कृष्ण। वसुदेवसुतं देवं कंसचारूणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अदा पञ्चदशोऽध्यायः। श्रीभगवानुवाच। ऊर्ध्वमूलामदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्सं वेद स वेदवित्। अरशोध्वं प्रस्तुता सरसशाखा गुणप्रबुद्धा विषया प्रबालाः अजस्तमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येन ततोपलभ्यते नान्तो न चातिर्गरससन्ततिष्ठा। अश्वत्थमेनां सुविरूपमूलम् असङ्गशास्त्रेण दृढेन चित्वा ततः पदन्तः परिमार्गितव्यै यस्मिन् गता न विनिवर्तन्ते भूयः तमेव चाद्यं पुरुषं तपब्धे। यतः प्रवृत्ति प्रस्तुता पुराणी निर्माणमोहादिसन्दोषा आदात्मनित्या विनिभुक्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्ज्ञै गच्छन्तमूलाः परमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः। यद्दत्त्वा न निवर्तन्ते तद्धामा पदमव्ययम् ममैवांशो जीवलोके जीवभूता सनातनः। मनःशस्त्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्नुमतीश्वरः। गृहीत्वैतानि संयाति वायुर्गन्धानि वासय श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानो वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यप्रकृतात्मानो नैनं पश्यन्यचेतसाम्। यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तद्देशो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्पमीकौषधी सर्वास् सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणाप्राणसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं गुणिसन्धिविष्टो मतः स्मृतिज्ञानमपोदनं च वेदैत सर्वे ग्रहमेद वेद्यो वेदान्तकृत्वे वेदविदेव चाद्यम्। द्वाविमौ पुरुषौ लोके चराक्षर एव च चरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मे उदाउदः यो लोकात्रयामामिस्य विभत्याज्वय ईश्वरः। यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः। अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्वदति नाम सर्वभावेन भारत। इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ। एतद्भूत्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयो योगो नाम पञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। योगेशं सच्चिदानन्दं वासुदेवावजाप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुं। जय श्रीकृष्ण।